शान्तुओ जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। काव्य प्रकाशे यह ग्रंथः अभिनवगुप्तस्य रसस्वरूप विषयकं मतं व्याख्याति। तद विषये विचारितम्। तत्र काव्य प्रकाशे वर्तते अभिव्यक्तः स्थायी सामाजिकानां स्थायी भावः शृंगारादिकः रसः उच्यते। एतावत् ग्रंथं यावत् रससूत्रे विभावादयः ये पदार्थाः तेषां विचारः कृतः। अग्रे काव्य प्रकाशे रसस्य लोकोत्तरता साध्यते। तत्र विशेष रूपेण पंचम्यर्थः विचार्यते। रससूत्रे विभावानुभाव व्यभिचारी संयोगाद अत्र पंचमी अस्ति। पंचम्या हेतुत्वम् उच्यते। कारणत्वं प्रतिपाद्यते, कार्यकारण भावः बोध्यते। तर्हि अत्र प्रश्नः भवति यत् विभावानुभाव व्यभिचारी संयोगाद इत्यत्र पंचम्या कीदृशं कारणत्वं बोध्यते। कारणं हि त्रिविधं भवति। कारकं, ज्ञापकं, व्यंजकं च। तत्र पंचम्या कारक कारणत्वं ज्ञापक कारणत्वं वा न प्रतिपाद्यते, अपितु व्यंजक कारणत्वं बोध्यते इति अग्रिमेण ग्रंथेन प्रतिपादितम् अस्ति। तत्र कारक कारणत्वं न बोध्यते इति प्रतिपादयति स च न कार्यः इति वाक्येन। स रसः कार्यः नास्ति। एतेन सूच्यते यत् विभावादि संयोगः कारक कारणं नास्ति। कारक कारणं तदुच्यते यत् पूर्वम् अनभिव्यक्तं पदार्थं जनयति। यथा मृत्तिका, घटः, कुंभकारः इत्यादीनि कारणानि कारक कारणानि सन्ति। तो यानि कारणानि पूर्वम् असिद्धं पदार्थं जनयन्ति तानि जनकानि एव कारणानि कारक कारणानि उच्यन्ते। कारक कारणैः जन्यः पदार्थः कार्यः उच्यते। अत्र प्रतिपाद्यते यत् रसः कार्यः नास्ति। एतेन प्रतीयते यत् विभावादि संयोगः रसस्य
कारकम कारणम नास्ति। यदि कारकम कारणम भवेत् तदा तु रसे कार्यत्वं भवेत्, रसः कार्यः इति वक्तुं शक्येत। अतः उक्तं स न कार्यः। तत्र किं कारणं? रसस्य कार्यत्वाभावे कः हेतुः इति यदि विचारः क्रियते तर्हि अग्रिमेण वाक्येन उच्यते विभावादि नाशेपि तस्य संभव प्रसंगात्। अत्र संभव शब्दस्य अर्थः वर्तते सत्ता। रसस्य कारणं विभावादि परामर्शः भवति, विभावादि ज्ञानं वर्तते। एतद् विभावादि ज्ञानम् आत्मनः गुणः अस्ति। आत्मगुणः निमित्त कारणं भवति। किंचिदपि कार्यं प्रति आत्मगुणानां निमित्त कारणत्वम् इति स्वीक्रियते। तो यदि रसः कार्यः स्यात् तर्हि विभावादि ज्ञानं, विभावादि परामर्शः तस्य रसस्य निमित्त कारणं भवेत्। तदा निमित्त कारणं यदस्ति तस्य विनाशेपि तस्य रसस्य संभवस्य सत्तायाः प्रसंगः स्यात्। लोके दृश्यते हि यदा कार्यम् उत्पन्नं भवति तदा यदि तस्य निमित्त कारणस्य नाशः भवति तदा कार्यस्य नाशः न भवति। कार्यस्य संभवः भवत्येव, सत्ता भवत्येव। यदि घटः उत्पन्नः तदनन्तरं कुंभकारः मृतः, चक्रं भग्नं, दण्डः भग्नः, तदापि दण्डादीनां निमित्तकारणानां नाशे सत्यपि घटरूपस्य कार्यस्य संभवः भवति, सत्ता भवति। तो निमित्त कारण नाशे कार्यनाशः न भवति इति नियमः वर्तते। अत्र किं भवति? विभावादि ज्ञाननाशे सति रसस्यापि सत्ता न भवति, रसोपि लुप्यते। यतो हि पूर्वम् उक्तं विभावादि जीवितावधिः रसः अस्ति। यावत् विभावादीनां जीवनं भवति, परामर्शः भवति सहृदयेन, तावदेव विभावादि विशिष्ट रत्यादि रूपः रसः तिष्ठति। अतः रसः कार्यः इति वक्तुं न शक्यते। तदेव उक्तं वर्तते तथा च न इयं हेतौ पंचमी हेतुता ही रसस्य कार्यत्वे स्यात्, किंतु अत्र तथा न संभवति। विभावादि परामर्शस्य आत्मगुणतया
निमित्त कारणत्वाभ्युपगमे तन्नासेपि तदनुवृत्ति प्रसंगात् तस्य रसस्य अनुवृत्ति स्यात् स्थितिः स्यात् अतः रसः कार्यः नास्ति। एवं पंचम्या कार्यकारणभावः कारकत्वं वा हेतुत्वं बोध्यते इति वक्तुं न शक्यते। तदेव उक्तं काव्यप्रकाशकृता स च न कार्यः विभावादि नाशेपि तस्य संभव प्रसंगात् इति। तर्हि रसः ज्ञाप्यः भवेत् यथा धूमेन वह्निः पर्वतादौ ज्ञाप्यते तत्र पर्वतो वह्निमान् धूमात् इत्यत्र पंचम्या ज्ञाप्यत्वम् अथवा ज्ञाप्य ज्ञापक भावः यथा बोध्यते तर्हि विभावादि संबंधः ज्ञापकः भवेत् विभावादि संयोगः ज्ञापकः भवेत् तो विभावादि संयोगः ज्ञापकः हेतुः भवतु नाम। तर्हि विभावादि संयोगस्य रसं प्रति ज्ञापक हेतुत्वमपि अग्रे निराक्रियते। अग्रे उच्यते नापि ज्ञाप्यः अयं रसः ज्ञाप्यः नास्ति यतो हि ज्ञाप्यः सपदार्थः भवति लौकिकः यः ज्ञापक ज्ञानात् पूर्वमेव क्वचित् सिद्धः भवति। यथा पर्वते पूर्व सिद्धः एव वह्निः धूमज्ञानात् ज्ञाप्यते एवमेव प्रदीपेन प्रकोष्ठे पूर्वमेव स्थितः प्रदीपेन अंधकारापसारणद्वारा ज्ञाप्यते। तदेव उच्यते नापि ज्ञाप्यः सिद्धस्य तस्य असंभवात् सिद्धस्य रसस्य अभावात्। अनुभव काले एव हि रसस्य सत्ता भवति विभावादि परामर्श काले एव रसस्य सत्ता भवति न ततः पूर्वं भवति नापि च पश्चात् भवति। अतः अत्र धूमात् इत्यादौ यथा ज्ञापक हेतौ पंचमी भवति तथा अत्र न स्वीकर्तुं शक्यते यतो हि रसः पूर्वं केनापि प्रमाणेन सिद्धः नास्ति। वह्निस्तु प्रत्यक्षेण क्वचित् महानशादौ दृष्टः भवति सिद्धः भवति स एव पर्वतादौ अनुमिति विषयः भवति किंतु रसः तथा क्वचित् पूर्वं नानुभूतः अतः तस्य सिद्धत्वस्य अभावेन ज्ञाप्यतापि न भवति। अतः उक्तं नापि ज्ञाप्यः सिद्धस्य तस्य रसस्य असंभवात् तस्य सिद्धत्वाभावात्।
लोके हि द्विविधम एव कारणम लभ्यते, कारकम जनकम ज्ञापकम च। ज्ञापकम पूर्वसिद्धम पदार्थम ज्ञापयति, कारकम कारणम पूर्वम असिद्धम कार्यम जनयति अथवा अभिव्यनक्ति इंद्रिय गोचरताम नयति। अपितु विभावादिभिः व्यञ्जितः चर्वणीयः रसः भवति, आस्वादनीयः भवति। विभावादि समकालमेव, विभावादि चर्वण समकालमेव, परामर्श विभावादि परामर्श समकालमेव तस्य स्थितिः भवति। इत्थं विभावादि संयोगः न कारक कारणम नापि ज्ञापक कारणम। तर्हि प्रश्नः भवति कि लोके द्विविधम एव कारणम प्रसिद्धम, तर्हि पंचम्यायत्र कीदृशं कारणत्वं बोध्यते। अतः मूले शंकते कारक ज्ञापकाभ्याम अन्यत् क्व दृष्टम इति चेत यदि एवं शंका क्रियते यत् कारक ज्ञापकाभ्याम अन्यत् किमपि कारणं न भवति, तर्हि एतादृशी शंका न कर्तव्या। कारक ज्ञापकाभ्याम भिन्नम एकम भवति व्यंजक रूपम कारणम यल्लोके न दृष्टम न क्वचित् दृष्टम, अतएव तस्य अलौकिकत्वं सिद्ध्यति। व्यंजकत्व रूपम यत् कारणत्वं व्यंजकम यत् कारणं वर्तते तल्लोके न दृष्टम इति भवता यदुच्यते तेन तस्य अलौकिकत्वं सिद्ध्यति। न क्वचित् दृष्टम इत्यनेन तस्य व्यंजक कारणस्य ख पुष्पवत् अभावः कल्पयितुं न शक्यते, अपितु स अस्ति किंतु तत्र अलौकिकत्वं वर्तते, लोकात् उत्तरत्वं वर्तते। लोके क्वचित् अदृष्टः व्यंग्य व्यंजक भावः अलौकिकः अस्ति, तदेव उच्यते तस्य व्यंग्य व्यंजक भावस्य व्यंजकत्वस्य वा अलौकिकत्वस्य सिद्धिः भूषणं वर्तते, अलंकारः वर्तते, न तु दूषणं। दोषः नास्ति। तो न क्वचित् दृष्टम इति अलौकिक सिद्धे भूषणमेतत् न दूषणम्। तर्हि पंचम्या व्यंजकता रूपा कारणता उच्यते। एवं रस पदार्थः व्यंग्यः वर्तते। अग्रे अस्ति रस निष्पत्तिः। तत्र रस पदार्थः रस शब्दस्य अर्थः यदि स्थायी भावः स्वीक्रियते तर्हि अर्थः भवति स्थायिनः निष्पत्तिः भवति। अत्र स्थायिनः निष्पत्तिः नाम न कृतिः वर्तते
नापि च ज्ञप्तिः अस्ति अपितु व्यक्तिः अस्ति। रसपदार्थः स्थायिनः चर्वणा अस्ति अथवा चर्वणा विषयः स्थायी रसः उच्यते। तो एवमेव स्वीकर्तुं शक्यते चर्वणा विषयः स्थायी रसः। एवं रसपदार्थः एकः विशिष्टः वर्तते यत्र स्थायित्वम् अपि भवति, स्थायी भावत्वम् अपि भवति, एवं चर्वणा विषयत्वम् अपि भवति। तर्हि चर्वणा विषयः स्थायी रसः। अत्र चर्वणारूपः यः अंशः वर्तते सोऽंशः पूर्वं सिद्धः न भवति। अतः चर्वणां विभावादि संयोगः जनयति, चर्वणांशं जनयति। रसपदार्थस्य एकदिशः या चर्वणा वर्तते तं विभावादि संयोगः संबंधः जनयति। किंतु स्थायी भावः सहृदय चेतसि पूर्वमेव वासनारूपेण स्थितः भवति। अतः पूर्वसिद्धं रत्यादिरूपं स्थायी भावं विभावादि संयोगः ज्ञापयति। इत्थं रस पदार्थे चर्वणा विषय स्थायी रूपे रस पदार्थे चर्वणांशे कार्यता वर्तते, एवं च स्थायी भावांशे ज्ञाप्यता वर्तते। तर्हि रसस्य व्यंग्यता का अस्ति? व्यंग्यता नाम कार्यता भिन्ना ज्ञाप्यता अथवा ज्ञाप्यता भिन्ना कार्यता। यह पदार्थः अंशतः कार्यः भवति, अंशतश्च ज्ञाप्यः भवति। स एव व्यंग्यः उच्यते। एवं व्यंजकः स उच्यते यह अंशतः ज्ञापकः भवति, अंशतः कारकः जनकः भवति। तो विभावादि संबंधः, विभावादि परामर्शः यह वर्तते स पूर्वं अवर्तमानां चर्वणां जनयति। अतः तत्र कारकता वर्तते, कारक कारणता वर्तते। किंच स्थायी रूपम अंशम पूर्वसिद्धम अंशम ज्ञापयति। अतः तत्र विभावादि परामर्शे विभावादौ ज्ञापकता वर्तते। एवं ज्ञापकता करम्बिता कारकता अथवा कारकता करम्बिता ज्ञापकता व्यंजकता उच्यते। व्यंजकता पदार्थः अस्ति, कारकता भिन्ना अथवा कारकता विचित्रिता ज्ञापकता, ज्ञापकता विचित्रिता कारकता। व्यंग्यता वर्तते
कार्यता विचित्रिता ज्ञाप्यता, ज्ञाप्यता विचित्रिता कार्यता वा एवं विधा वक्तुं शक्यते। तो विभावादिषु विभावादि संबंधे संयोगे व्यंजकता अस्ति। यतो हि विभावादि संयोगः यम रस पदार्थं व्यनक्ति तत्र अंशतः कार्यता अस्ति, अंशतश्च ज्ञाप्यता वर्तते। यथा नरसिंहः न नरः न सिंहः अपितु नरत्वाभिन्नं सिंहत्वं, सिंहत्वाभिन्नं नरत्वं वा यत्र अस्ति व्यासक्ता यत्र प्रकारता भवति तर्हि रस पदार्थः चर्वणा विषयः स्थायी अथवा स्थायिनः चर्वणा इति स्वीकर्तव्यम्। तर्हि व्यंजकता रूपा कारणता अत्र पंचम्या प्रतिपाद्यते। एतादृशी व्यंजकता लोके न दृष्टा, अतः अलौकिकत्वम् अत्र सिद्ध्यति। व्यंग्यत्वेन रसस्य अलौकिकत्वं सिद्ध्यति। तदेव अग्रे प्रतिपाद्यते काव्य प्रकाशे कि पूर्वं तु रसे केवलायाः कार्यतायाः केवलायाः ज्ञाप्यतायाश्च निषेधः कृतः। इदानीं अंशतः कार्यता ज्ञाप्यता च प्रतिपाद्यते। यतो हि विशिष्टः रसः कार्यः नास्ति, किंतु तदंशे चर्वणारूपे अंशे कार्यता वर्तते। अतः कार्यता विशिष्टांशे आरोप्यते। अतः चर्वणायाः निष्पत्तिः भवति, उत्पत्तिः भवति, सा तु विशिष्टे रस पदार्थे आरोपिता। अतः आरोपितं कार्यत्वं रसेपि स्वीकर्तुं शक्यते। तदेव उच्यते चर्वणा निष्पत्त्या, चर्वणायाः उत्पत्त्या तस्य निष्पत्तिः, तस्य रसस्य निष्पत्तिः उत्पत्तिः उपचरिता वर्तते, आरोपिता वर्तते इति कार्योपि उच्यताम्। एवं रसः अंशतः कार्योपि वक्तुं शक्यते। यतो हि चर्वणा विषय स्थायी रूप रस पदार्थे चर्वणांशे या वर्तते उत्पत्तिः कार्यता, सा समूहे चर्वणा विषय स्थायी रूपे रसे आरोपिता। अतः कार्योपि उच्यताम्। यह ज्ञाप्यः भवति स कस्यचित् ज्ञानस्य विषयः भवति। एवं स्थायी रूपे अंशे ज्ञाप्यता वर्तते। अतः ज्ञाप्योऽपि रसः वक्तुं शक्यते।
अग्रे प्रतिपाद्यते अयं गोचरः अस्ति ज्ञानस्य विषयः वर्तते रसः अतः तत्र ज्ञाप्यतापि वक्तुं शक्यते। तर्हि कीदृशस्य ज्ञानस्य गोचरः अस्ति तर्हि प्रतिपाद्यते लौकिक प्रत्यक्षादि प्रमाण ताटस्थ्यावबोधशाली मितयोगी ज्ञान वेद्यांतर संस्पर्श रहित स्वात्म मात्र पर्यवसित परिमितेतर योगी संवेदन विलक्षण लोकोत्तर संवेदन गोचरः रसः भवति इति प्रत्ययः अपि ज्ञेयः अपि ज्ञाप्यः अपि अभिधीयताम् उच्यताम् वक्तुं शक्यते रसः। अत्र चतुर्णां ज्ञानानाम् उल्लेखः वर्तते। एकं ज्ञानं लौकिकं प्रत्यक्षादि वर्तते यत् इंद्रियार्थ सन्निकर्षजन्यं भवति। अतः उक्तं लौकिकं प्रत्यक्षादि रूपं यत् प्रमाणम्। अत्र प्रमाण शब्दे ल्युट् प्रत्ययं भावे केचन टीकाकाराः व्याख्यान्ति। अतः लौकिकादि प्रत्यक्ष रूपाया प्रमा ज्ञानम् एतद् ज्ञानम् इंद्रियादि प्रमाणेन जन्यते इंद्रियार्थ सन्निकर्षेण जन्यते। तादृशं यत् ज्ञानं वर्तते लौकिकं प्रत्यक्षादि रूपं ज्ञानं तस्य गोचरः तस्य विषयः अयं रसः नास्ति इति प्रसिद्धमेव। न हि रसः चक्षुषा साक्षात् क्रियते श्रवणेन वा साक्षात् क्रियते। इत्थं लौकिकं यत् वर्तते प्रत्यक्षादि रूपं ज्ञानं तस्य गोचरः अयं रसः नास्ति। लौकिकादि प्रत्यक्षादि प्रमाणम् इति एकं ज्ञानम्। अपरं वर्तते ताटस्थ्यावबोधशाली मितयोगी ज्ञानम्। एकः मितयोगी भवति युञ्जान योगी भवति तस्य ज्ञानम् अथवा तद् योगी रूपं ज्ञानमेव आत्मा। तर्हि मितयोगी ज्ञानं मितयोगी शब्देन युञ्जान योगी गृह्यते। तो युञ्जान योगी ज्ञानं यत् भवति तत् लौकिक प्रमाण ताटस्थ्येन भवति इत्यपि व्याख्यानं वर्तते। तत्र योगज सन्निकर्षः भवति येन मितस्य योगिनः युक्तस्य योगिनः ज्ञानं भवति। अत्र मितयोगी ज्ञाने ताटस्थ्यम् अवभाषते उदासीनता भाषते। मितयोगी ज्ञाने ये पदार्थाः घटपटादयः भाषन्ते तेषु पदार्थेषु
परस्पर ताटस्थ्यम भाषते, भेदः भाषते। अयं घटः अयं पटः इति एवं विषयाणां तत्र ताटस्थ्यम् अपि औदासीन्यम् अपि परस्पर भेदः अपि भासितः भवति। एवं विषयाणां ताटस्थ्यं भेदः प्रतीयते, तथा यः विषयी भवति, ज्ञाता यः भवति, ततः अपि विषयेषु भेदः प्रतीयते। ज्ञातृज्ञेययोः तत्र भेदावभासः भवति। अतः ताटस्थ्यावबोधशाली यत् वर्तते मितयोगिनः ज्ञानम्, यस्मिन् मितयोगी ज्ञाने विषयाणां परस्परं ताटस्थ्यम् आभाषते, एवं ज्ञातुः ज्ञेयानां च परस्पर भेदः प्रतीयते। तादृशं ज्ञानं वर्तते द्वितीयम्। एतादृशस्य ज्ञानस्यापि विषयः रसः न भवति, यतो हि तत्र विभावादिषु सहृदयस्य ताटस्थ्यं न प्रतीयते, भेदः न प्रतीयते कि मत्तः एते विभावादयः भिन्नाः सन्ति। यतो हि तत्र साधारण्येन ते प्रतीयन्ते विभावादयः। यदि ताटस्थ्यस्य बोधः भवेत् तदा सामाजिक निष्ठस्य रत्यादि भावस्य उद्बोधः न भवेत्। अतः मितयोगी ज्ञानं यदस्ति यत् ताटस्थ्यावबोधशाली भवति, ताटस्थ्यस्य अवबोधेन आभासेन यत् शालते शोभते तद्भवति मितयोगी ज्ञानम्। ताटस्थ्यं नाम अत्र विषययोः विषयविषयिनोः वा भेदः वर्तते। तो भेदावगाहि ज्ञानम् अत्र भवति। अत्र योगिनः प्रतीयते यत् एते ज्ञायमाना पदार्था मत्तो भिन्नाः सन्ति, एवं परस्परम् अपि ते भिन्नाः सन्ति। तर्हि एतादृशं ज्ञानं सहृदये न भवति। अतः द्वितीयं ज्ञानं जातं ताटस्थ्यावबोधशाली मितयोगी ज्ञानम्। अथवा एवमपि व्याख्यानं लौकिकं प्रत्यक्षादि ज्ञानम् एवं प्रमाणस्य लौकिक प्रमाणस्य ताटस्थ्येन अवबोधः येषां भवति योगज सन्निकर्षेण यः बोधः वर्तते इत्यपि व्याख्यानम् अस्ति। किन्तु एतदेव अत्र ज्ञातव्यं भवति यत् मितयोगी ज्ञाने विषयाणां परस्परं भेदः आभाषते, एवं ज्ञातुः ज्ञेयस्य चापि भेदः अवभाषते इति वर्तते द्वितीयं ज्ञानम्। तृतीयं ज्ञानं वर्तते वेद्यांतर संस्पर्श रहित स्वात्म मात्र पर्यवसित परिमितेतर योगी संवेदनम। परिमितः यः योगी वर्तते तस्मात् इतरः भिन्नः। तो परिमितः योगी तु वर्तते युञ्जान योगी, तदितरः ततः उत्कृष्टः योगी वर्तते युक्त योगी। युक्तस्य सर्वदा भानम् चिंता सह कृतोपरः इति उक्तं वर्तते। तर्हि परिमितेतर शब्देन अत्र युक्त इति ग्राह्यं। तो युक्त योगिनः परिमितेतरस्य युक्त योगिनः
यत् संवेदनं भवति तत् संवेदनं कीदृशं भवति तर्हि उच्यते वेद्यांतर संस्पर्श रहितम्। क्वचित् काव्य प्रकाशे पाठ लभ्यते वेद्य संस्पर्श रहितम्। अंतर शब्द प्रयोगः तत्र नास्ति। वस्तुतः स एव पाठः समीचीनः। वेद्यस्य घटपटादेः संस्पर्शेन उपरागेण संबंधेन रहितं भवति परिमितेतर योगिनः संवेदनं ज्ञानम्। युक्त योगिनः ज्ञानं स्वात्मनि एव विश्रान्तं भवति। तस्मिन् ज्ञाने कश्चन अपि विषयः न प्रकाशते। वेद्यस्य विषयस्य उपरागः तत्र न भवति। अतः वेद्योपराग रहितं भवति। एवं च स्वात्ममात्रे पर्यवसितं भवति। स्वस्मिन्नेव ज्ञानं स्वस्मिन्नेव स्वरूपे एव पर्यवसितं भवति। विषयाकारं स न गृह्णाति। अतः मितयोगी यः भवति तस्य ज्ञानं तु विषयाकारं गृह्णाति। असौ अपरिपक्व योगी वर्तते। अतः तत्र ज्ञाने विषयाः परस्पर भिन्नत्वेन आभासन्ते, किन्तु मितेतर योगी परिपक्वः यः योगी वर्तते, युक्त नाम्ना यः अभिधीयते, तस्य संवेदनं ज्ञानं वेद्य संस्पर्श रहितं भवति, वेद्योपराग रहितं भवति एवं स्वात्ममात्रे एव पर्यवसितं भवति। स्वरूपम एव तत्परामृशति। अन्यत् वेद्यं घटपटादि रूपं तज्ज्ञानं न परामृशति। एतादृशस्य परिमितेतर योगिक संवेदनस्य विषयः रसः नास्ति। यतो हि सहृदयस्य ज्ञाने विभावादयः पदार्थाः भाषन्ते। तत्र विभावादि रूप वेद्योपरागः सहृदय ज्ञाने भवति। अतः त्रीणि यानि ज्ञानानि सन्ति। लौकिक प्रत्यक्षादि प्रमाणं लौकिक प्रत्यक्षादि ज्ञानं, ताटस्थ्यावबोधशाली मितयोगी ज्ञानम्, एवं वेद्य संस्पर्श रहितं स्वात्ममात्र पर्यवसितं यत् वर्तते परिमितेतर योगिनः संवेदनम्। एतानि यानि त्रीणि संवेदनानि सन्ति, ज्ञानानि सन्ति, तेभ्यः एतेभ्यः संवेदनेभ्यः विलक्षणं भिन्नं यत् वर्तते लोकोत्तरं स्वसंवेदनं, स्वस्य सहृदयस्य संवेदनं ज्ञानं, तस्य ज्ञानस्य गोचरः अयं रसपदार्थः भवति इति प्रत्ययोऽपि अभिधीयताम्। अतः रसः उक्त त्रिविध ज्ञान भिन्न सहृदय ज्ञान गोचरत्वेन ज्ञेयः अपि वर्तते, प्रत्ययः अपि वर्तते। एतादृशं ज्ञानं रसं प्रकाशयति। अतः स ज्ञाप्यः अपि वर्तते। इत्थं रसे ज्ञाप्यतापि वर्तते, इत्थं च रसे ज्ञाप्यतापि अस्ति, कार्यतापि अंशतः अस्ति। विभावादिषु कारकतापि वर्तते, ज्ञापकता। अतः उभयोः मिश्रण रूपा व्यंजकता अस्ति।
एवं व्यंग्य व्यंजक भावः यः वर्तते स एव अत्र पंचम्या उच्यते। पुनः दर्शनान्तरे प्रसिद्धं वर्तते ज्ञानं निर्विकल्पकं ज्ञानम्। यत्र ज्ञाने संबंधः न भाषते, विशेष्य विशेषण भावः न भाषते, निष्प्रकारकं यत् ज्ञानं भवति, इदम् अस्ति किमपि वस्तु इति रूपं यत् ज्ञानं। यदि कश्चन बालः पूर्वं घटं पश्यति तर्हि किंचित् वस्तु अस्ति इत्येव तत्र आभासः भवति। तत्र घटत्वं वर्तते, तस्य नाम घटः वर्तते इति नाम जात्यादि संबंधः तत्र न आभाषते। तो विशेष्य विशेषण भावा नवगाही ज्ञानं यदस्ति तत् उच्यते निर्विकल्पकम्। अयं निर्विकल्पक ज्ञानेनापि रसः ग्रहीतुं न शक्यते, निर्विकल्पक ज्ञानस्य विषयः नास्ति। तद्ग्राहकं च निर्विकल्पकं न निर्विकल्पकं। कथं निर्विकल्पक ज्ञाने संबंधस्य ज्ञानं न भवति, अत्र तु विभावादि परामर्शस्य ज्ञानं भवति। विभावादि संबंधः अत्र भाषते, अतः उच्यते तद्ग्राहकं च न निर्विकल्पकं विभावादि परामर्श प्रधानत्वात्। विभावादि परामर्शः एव अत्र प्रधान रूपेण भाषते। नाम जात्यादि विशेष शून्यं ज्ञानं निर्विकल्पकं भवति। पुनश्च तर्हि सविकल्पक ज्ञान गोचरः अयं भवतु, तर्हि उच्यते नापि सविकल्पकं ग्राहकं भवति। तद्ग्राहकं रसस्य ग्राहकं सविकल्पक ज्ञानं नाम जात्यादि योजना सहितं वर्तते। अस्मिन् ज्ञाने यः पदार्थः भाषते तस्य पदार्थस्य नाम अपि प्रतीयते। एवं च तन्निष्ठः जात्यादि रूपः धर्मः अपि प्रतीयते। अतः सप्रकारकं ज्ञानं निर्विकल्पकं सविकल्पकम् उच्यते। तर्हि सविकल्पक ज्ञानस्य अयं गोचरः नास्ति, यतो हि चर्व्यमानस्य अलौकिकानंदमयस्य स्वसंवेदन सिद्धत्वात्। स्वसंवेदने एव रसः सिद्धः वर्तते। सविकल्पक ज्ञान विषयः यः भवति स सविकल्पक ज्ञानोत्पत्त्या पूर्वमेव स सिद्धः भवति, तस्य सत्ता तत्र भवति। एवं सविकल्पक ज्ञानं यदा उत्पद्य नश्यति तदनन्तरम् अपि सविकल्पक ज्ञान विषयस्य घटादि रूपस्य स्थितिः भवति। अयं तु चर्व्यमाणः एव भवति, आस्वाद्यमानः एव भवति, आस्वाद काले एव सत्ता भवति। एवं लोकोत्तर आनंदमयः अयं वर्तते। अयं सातिशयः लोकात् लौकिक विषय प्राप्त्युद्भव सुखात् उत्तरः उत्कृष्टः अयं वर्तते। लोके इष्टः पदार्थः लभ्यते तर्हि इष्ट पदार्थ लाभेन ज्ञानं भवति, आनन्दः भवति, सुखं भवति, स लौकिकः अस्ति।
किंतु अलौकिकः आनन्दस्वरूपः चर्व्यमाणः एव यः रसः वर्तते स स्वसंवेदन सिद्धत्वात् स्वसंवेदने एव स्वात्मक प्रतीति काल एव सिद्धत्वात् अतः सविकल्पक ज्ञानस्य अयं गोचरः न भवति। एवं निर्विकल्पक ज्ञान विषयता अत्र नास्ति, सविकल्पक ज्ञान विषयता नास्ति, तर्हि उभयाभावस्वरूपः य भवति स उभयरूपः भवति। तर्हि अत्रापि निर्विकल्पक ज्ञान गोचरतापि अंशतः वर्तते, एवं सविकल्पक ज्ञान गोचरतापि अंशतः वर्तते इति उभयाभावस्वरूपः अयं भवति रसः। अतः पूर्ववत् अस्य लोकोत्तरता एव सिद्ध्यति। यथा रसे ज्ञाप्यतापि वर्तते, आरोपिता ज्ञाप्यतापि वर्तते, कार्यतापि आरोपिता तत्र वर्तते, तो उभयाभावस्वरूपः यथा रसः ज्ञाप्यः अंशतः एवं च कार्यः अंशतः, तथैव अत्र सविकल्पक विषयता एवं च निर्विकल्पक ज्ञान विषयता अंशतः कल्पयितुं शक्यते। अतः उभयाभावस्वरूपस्य उभयात्मकत्वम् अपि पूर्ववत् लोकोत्तरतामेव गमयति, तो रसस्य लोकोत्तरतामेव प्रतिपादयति इति न तु विरोधं प्रतिपादयति इति श्रीमदाचार्याभिनवगुप्तपादाः रसस्वरूपं व्याख्यान्ति इति ग्रन्थकारः वदति। इत्थं काव्यप्रकाशे चतुर्थोल्लासे यत् रससूत्रं वर्तते तस्य चत्वारः प्रसिद्धाः ये व्याख्यातारः सन्ति, तद्विषये काव्यप्रकाशे यदुक्तं तद्विषये यथामति अत्र उपस्थापितं वर्तते। रससूत्रे केवलस्य विभावस्य उपादानं नास्ति कि विभाव संयोगाद रसः अनुभाव संयोगाद रसः अपि व्यभिचारी संयोगाद रसः अपितु मिलितानां तत्र वर्तते उपादानं। तत्र कारणम् अस्ति यत् केवल एकस्यैव उपादाने नियतस्य रसस्य अभिव्यक्तिः न स्यात्। यथा हि व्याघ्रादयः ये भवन्ति ते विभावाः यथा भयानकरसस्य भवन्ति तथैव वीरस्य अद्भुतस्य रौद्रस्य च भवन्ति। शूरः व्याघ्रात् न बिभेति, अतः तत्र उत्साहः अभिव्यज्यते। यः व्याघ्रं कदाचिदपि न दृष्टवान् तस्मिन् विस्मयः अभिव्यज्यते। वीरस्य अद्भुतस्य रौद्रस्य च अपि व्याघ्रादयः विभावाः भवन्ति, न केवलस्य भयानकस्यैव। अतः विभाव संयोगाद रस निष्पत्तिः इति कथनेन अनैकान्तिकता भवति। यत् कः रसः अत्र व्याघ्रादि विभावे अभिव्यज्येत इति। एवं अश्रुपातादयः ये अनुभावाः सन्ति ते यथा श्रृंगारे भवन्ति तथा करुणभयानकयोः अपि भवन्ति। एवं चिन्तादयः व्यभिचारी भावाः ये सन्ति ते श्रृंगारस्य इव वीरस्य करुणस्य भयानकस्य च भवन्ति। अतः पृथक् पृथक् यदि उपादीयन्ते एते तदा केवलैः विभावैः केवलैः अनुभावैः केवलैः व्यभिचारिभिश्च
नियतस्य रसस्य अभिव्यक्तिः न स्यात्, अतः मिलितानामेव उपदेशः कृतः इति काव्यप्रकाशकारः अग्रे वदति। व्याघ्रादयो विभावा भयानकस्येव वीराद्भुतरौद्राणाम् अश्रुपातादयः अनुभावाः शृङ्गारस्येव करुणभयानकयोः, चिन्तादयः व्यभिचारिणः शृङ्गारस्यैव वीरकरुणभयानकानाम् इति पृथक् अनैकान्तिकत्वात् सूत्रे मिलिता एव निर्दिष्टाः इति। एवं अस्मिन् पर्याये चतुर्थोल्लासे रससूत्र व्याख्यानं यावत् प्रतिज्ञातम् आसीत् तत् अद्य पूर्णतां गच्छति।